नमस्काराः बन्धवः। पुनरेकवारं वयं वादिप्रकरणपाठे सङ्गताः स्मः। विगते पञ्चषष्टितमे पाठे गदधातुनिरूपणप्रसङ्गे प्रणिगदति इत्यत्र निर्नकारस्य अणत्वविधानार्थं निर्गदनद इत्यादि सूत्रं प्रक्रान्तमासीत्। तस्य व्याख्यानम् आरब्धम् अपि आसीत्, किन्तु सूत्रस्य संपूर्णस्य व्याख्यानं न सम्पन्नम् अजायत। अतः पुनरद्य निर्गदनद इत्यादि सूत्रं व्याख्यातुं प्रयत्यते। प्रणिगदति इत्यत्र प्रथमः उपसर्गः प्र इति वर्तते। तत्स्थम् अणत्वनिमित्तं वर्तते रेफः। तस्मात् अकार रूप अड व्यवधाने परः वर्तते नि इति उपसर्गः। तस्य निर्नकारस्य अणत्वं भवति। निर्गद नद पत पद घ्रू मा स्यति हन्ति याति वाति द्राति पसाति वपति वहति शाम्यति चिनोति देग्दिषु च इति सूत्रेण। सूत्रस्य अर्थः कः अस्ति? सूत्रेऽस्मिन् रसाभ्यां नोनः समानपदे अट् उपवाङ् व्यवायेपि इति सूत्रे अनुवर्तेते। उपसर्गादौ समासेपि अडौपदेशस्य इति सूत्रात् उपसर्गात् इति पदम् अनुवृत्तं भवति। पदत्रयम् अत्र सूत्रे वर्तते। नेह इति षष्ठ्येकवचनान्तं, गदनदादि इति आरभ्य देग्धिषु इति पर्यन्तं समस्तं सप्तमी बहुवचनान्तं अग्रे च इति अव्ययम्। ततः सूत्रस्य अर्थः भवति उपसर्गस्थात् निमित्तात् परस्य। यतोहि उपसर्गपदम् उपसर्गस्थे लाक्षणिकं वर्तते। यथा उपसर्गात् शुनोति इत्यादि सूत्रे तथैव अत्रापि। तो उपसर्गात् अर्थात् उपसर्गस्थात् निमित्तात्। उपसर्गेषु णत्वस्य निमित्तं वर्तते रेफः। प्र परा परि इत्येतेषु उपसर्गेषु यद्यपि प्रति इत्यत्रापि वर्तते रेफः, परन्तु तत्र रेफात् परः तकारः अपि अस्ति। तवर्गः तद्व्यवधाने तु णत्वं भवितुं नार्हति। अडादीनाम् एव व्यवधाने भवति, न तु अडाद्यतिरिक्त व्यवधाने। अतः तस्य ग्रहणं न भवति। तत्र प्र इति उपसर्गे णत्वनिमित्तं वर्तते रेफः। तस्मात् परः यः निर्नकारः तस्य नकारस्य णत्वं भवति। यतोहि सूत्रस्य अर्थः अस्ति उपसर्गस्थात् निमित्तात् परस्य निर्नस्य णकारादेशो भवति। कदा भवति? गदनदादिषु धातुषु परतः। गद धातौ परतः इदमेव उदाहरणं। प्रणिगदति। नद धातौ परतः अग्रे धातुः आगच्छति। अणद अव्यक्ते शब्दे अणोपदेशः वर्तते। उपदेशे आदिः णकारः अस्ति। तस्य णकारस्य णोन इति सूत्रेण नकारादेशो भवति। रूपं भवति नदति। तस्मिन् परे अपि उपसर्गस्थात् निमित्तात् परस्य निर्नकारस्य णत्वं
जायते अनेन सूत्रेण उदाहरणं प्रणिनदति अणद अव्यक्ते शब्दे धातुः अस्ति नद इत्यनन्तरं वर्तते पत पतलि गतौ अधः पतने पतति वृक्षात् पर्णं पतति पतति इति पत धातौ परतः उपसर्गस्थात् निमित्तात् परस्य निर्नस्यणत्वं भवति उदाहरणं प्रणिपतति प्रणिपातः इति प्रसिद्धं रूपं तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः पद इत्यग्रे वर्तते पद पदगतौ अयं धातुः दिवादौ वर्तते आत्मनेपदी अस्ति पद्यते इति रूपं भवति प्रणिपद्यते अत्र निर्नकारस्य णत्वं भवति प्रणिपद्यते इति रूपं जायते अग्रे वर्तते भूशब्दः भूशब्दस्य विषये विचारणा कर्तव्या भू इति संज्ञा वर्तते व्याकरणशास्त्रे भूसंज्ञा विधायकं सूत्रमस्ति दा धा ध्वदाप् अनेन सूत्रेण धारूपाणां च धातूनां भूसंज्ञा भवति किन्तु अदाप् इत्यनेन दाप् दैपोः भूसंज्ञायाः निषेधो भवति दाप् दैपोः भूसंज्ञा न भवति अदाप् इत्यत्र दाप् शब्देन दाप् धातुः अपि गृह्यते दैप धातुः अपि गृह्यते दाप् लवने दैप शोधने वर्तते दारूपाः धारूपाश्च धातवः के सन्ति प्रथमः धातुः अस्ति दुदाय दाने जुहोत्यादिः उभयपदी वर्तते ददाति दत्ते इति रूपं भवति तस्य उदाहरणं भविष्यति प्रणिददाति प्रणिदत्ते तथैव दुधाय धारणपोषणयोः अयमपि जुहोत्यादिः वर्तते धारूपः धातुः अस्ति तस्यापि भूसंज्ञा अस्ति अतः तस्मिन् परतः अपि निर्णस्य अणत्वं भवति उदाहरणं प्रणिदधाति प्रणिधत्ते अन्यः दारूपो धातुः वर्तते दाण दाने भ्वादिः तस्य दाणः स्थाने यच्छादेशो भवति पाघ्राद्मा स्थाम्ना दाण दृश्यर्ति सर्ति शद सदां पीब जिघ्र धाम तिष्ठ मान यच्छ पश्यर्छ धौ श्रिय सीदाः इति सूत्रेण तः रूपं भवति यच्छति तत्र प्रनि इत्यनयोः उपसर्गयोः योगे निर्नकारस्य णत्वे रूपं भवति प्राणि यच्छति यच्छति इत्यत्र यच्छ धातुः धा धातुरेव स्थानिकः धा धातुः आदेशः यच्छ धातुः अतः आदेशस्य स्थानिवत्वात् तत्र धा बुद्धिर्भवति दारूपस्य भूसंज्ञा अस्ति अतः यच्छति इत्यत्र यच्छ इति भूसंज्ञकः अपरः धातुः अस्ति भूसंज्ञकः दो अवखंडने दिवादिः रूपं भवति द्यति तत्र प्रनि अनयोः उपसर्गयोर्योगे निर्नकारस्य णत्वे रूपं भवति प्रणिद्यति अपरः भूसंज्ञकः धातुः अस्ति
देङ् देङ् रक्षणे आत्मनेपदी वादिः वर्तते तस्य रूपं भवति दयते तत्र प्रनि इति उपसर्गयोर्योगे निर्नकारस्य णत्वे रूपं भवति प्रणिदयते। अन्यश्च धारूपः धातुः अस्ति धेट् पाने वादिः तस्य लटि रूपं भवति धयति प्रनि इति उपसर्गयोर्योगे निर्नकारस्य णत्वे रूपं भवति प्रणिधयति। एवं च षट् धातवः संजाताः घुसंज्ञकाः दाप दैपोस्तु घुसंज्ञा नास्ति येषां घुसंज्ञा वर्तते ते धारूपाः चत्वारः धातवः सन्ति धारूपौ च द्वौ धातु वर्तेते। धारूपाः चत्वारः के सन्ति दुदाय दाने दान दाने देङ् रक्षणे दो अवखण्डने एते चत्वारः धारूपाः सन्ति। धारूपौ द्वौ धातु वर्तेते तौ कौ स्तः दुधाय धारणपोषणयोः धेट् पाने अतः षण्णाम् एतेषां धातूनां घुसंज्ञा अस्ति अतः एतेषु षट्सु घुसंज्ञकेषु परतः निर्नकारस्य णत्वं भवति। उदाहरणानि सर्वेषां दत्तानि। अत्र विचारः कर्तव्यः यत् लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया प्रतिपदोक्तौ यौ दारूपौ धातु दुदाय दाने इति दान दाने इति तौ घुसंज्ञकौ स्याताम्। एवं प्रतिपदोक्तः यः धारूपः धातुः दुधाय धारण पोषणयोः सः स्यात् घुसंज्ञकः। किन्तु ये त्रयः धातवः उक्ताः देङ् रक्षणे दो अवखण्डने धेट् पाने एतेषां त्रयाणां तु आदि च उपदेशे शिति इति सूत्रेण आत्वं भवति एचः दे धातोः एकारस्य आत्वे कृते दा इति रूपं जायते दो धातोः उकारस्य आत्वे कृते दा इति रूपं जायते धेट् धातोः एकारस्य आत्वे कृते धा इति रूपं जायते। अतः एते त्रयः धातवः धारूपाः धारूपाश्च लाक्षणिकाः संजाताः आदि च उपदेशे शिति इति सूत्रेण लक्षणेन आत्वे कृते दा धा इति रूपं सम्पन्नं भवति। अतः एते त्रयः धातवः लाक्षणिकाः सन्ति। अतः एतेषां त्रयाणां ग्रहणं तु घुसंज्ञा सूत्रे नैव स्यात्। अतः एतेषां त्रयाणां यदा घुसंज्ञा एव न भवेत् तदा कथम् एतेषु त्रिषु परतः निर्नकारस्य णत्वम् उदाहृतम् इति प्रश्नः अस्ति न वा? प्रश्नः अस्ति। तस्य प्रश्नस्य उत्तरं किम्? अत्र लक्षणप्रतिपदोक्त परिभाषा न प्रवर्तते। कुतः? यतोहि परिभाषान्तरं विद्यते गा मा दा ग्रहणेषु अविशेषः। गा मा दा ग्रहणेषु अविशेषः अर्थात गा ग्रहणे मा ग्रहणे दा ग्रहणे लक्षण प्रतिपदोक्त परिभाषा न प्रवर्तते। समान रूपेण यथा प्रतिपदोक्तानां तथैव लाक्षणिकानाम् अपि ग्रहणं कर्तव्यम्। अत्र दा शब्देन धा धातोरपि ग्रहणं कर्तव्यम्। यथैव दा विषये तथैव धा विषये अपि। दा धा विषये लक्षण प्रतिपदोक्त परिभाषायाः अप्रवृत्तौ यथैव प्रतिपदोक्तानां त्रयाणां धातूनां तथैव लाक्षणिकानाम् अपि त्रयाणां दाधारूपाणां धातूनां भूसंज्ञा
भवति एव। अवगतम्? त्रयः धातवः सन्ति प्रतिपदोक्ताः, दारूपाः धारूपाः के दुदाय दाने दुधाय धारण पोषणयोः दान दाने एतेषाम् अपि गुसंज्ञा भवति। त्रयः धातवः सन्ति लाक्षणिकाः, धेङ् रक्षणे दो अवखण्डने झेट्पाने एतेषाम् एचः एकारस्य वा ओकारस्य वा आदि च उपदेशे शिति इति सूत्रेण आत्वे कृते धा रूपं च जायते। अतः एते त्रयः लाक्षणिकाः सन्ति, एतेषाम् अपि भूसंज्ञा भवति गा मा दा ग्रहणे स्वविशेषः इति परिभाषा बलात्। अतः षट् धातवः सन्ति घुसंज्ञकाः। इदं तु अवगतम् एव। घुसंज्ञकाः धातवः कति संजाताः? षट्। परन्तु ये त्रयः लाक्षणिकाः सन्ति तेषां यत्र यत्र आत्वं भविष्यति तत्र तत्र धारूपता भविष्यति, तत्रैव घुसंज्ञा भविष्यति। सार्वधातुकेषु लकारेषु यत्र शितः विकरणाः भवन्ति श्यप शन्नादयः तत्र तु घुसंज्ञा न भवति, तत्र तु आत्वं न भवति। आदे च उपदेशे शिति इति सूत्रे अशिति इति निषेधात्। अशिति अर्थात सिद्ध विषये तु न। सिद्ध विषयाः सन्ति सार्वधातुक लकाराः चत्वारः, लट लोट लंग विधिलिंग। येषु चतुर्षु शितः विकरणाः भवन्ति शप् शन्नादयः। अतः एतेषु लकारेषु आत्वं न भवति, आर्धातुक विषये भवति। लिट् लुट् लृट् प्रभृतिषु लकारेषु यत्र सिद्ध विषयता नास्ति, शितः प्रत्ययाः न भवन्ति, तत्र भवति। लिटि तस्य स्थाने एषादेशे जातेपि सः एष यद्यपि शित वर्तते तथापि अत्र शित् शब्देन इत संज्ञक शकारादिः गृह्यते। अतः एषः ग्रहणं न भवति शित् शब्देन, अतः तत्रापि आत्वं जायते एव। सार्वधातुकेषु चतुर्षु लकारेषु आत्वा भावात् तत्र तु भूसंज्ञा न भविष्यति, यतोहि धारूपता नास्ति। घुसंज्ञायाः अभावे कथं लटि लकारे उदाहरणं दत्तं प्रणिधयते प्रणिधयति प्रणिध्यति एतानि उदाहरणानि कथं दत्तानि? एतेषु उदाहरणेषु धातोः धारूपता नास्ति, अतः घुसंज्ञा नास्ति। घुसंज्ञायाः अभावे घौ परतः यत् णत्विधानं तत्तु अत्र न प्रवर्तिष्यते। अतः प्रश्नः अस्ति त्रीणि उदाहरणानि कथं संगतानि? अस्यापि प्रश्नस्य समाधानं कर्तव्यम्। किमस्ति समाधानम्? अत्र यत् समाधानं तद् विशेषतया अवधानतया श्रोतव्यं स्मरणीयं च। भगवता भाष्यकारेण समाहितः अयं प्रश्नः। किं समाधानं कृतमस्ति? भगवता निर्गदनद इति सूत्रे घु मा इत्यस्य स्थाने घु इत्यग्रे मा वर्तते, निर्गदनद पद पद घु मा। घु मा इत्यनयोः शब्दयोः स्थाने घु प्रकृति मांग इति पठितमस्ति। किं पठितमस्ति? घु प्रकृति मांग। कः अस्य अर्थः? घु शब्देन घुसंज्ञकः, अग्रे मांग शब्देन ङित् मांग धातुः। मांग माने शब्दे च
मेङ् प्रणिधाने एतौ धातु गृह्यते भवति। भूसंज्ञकस्तु एते त्रयः एव प्रतिपदोक्ताः धारूपाः सन्ति। ये लाक्षणिकाः सन्ति दाधारूपाः तेषां तु सार्वधातुकेषु लकारेषु भूसंज्ञा नास्ति दाधारूपाभावात्। तेषां ग्रहणं कथं? तेषां ग्रहणार्थम् एव भू मांग अनयोः शब्दयोर्मध्ये प्रकृति शब्दः निवेशितः। प्रकृति शब्दस्य अन्वयः उभयत्र कार्यः। भू शब्देन सहापि मांग शब्देन सहापि। भू अर्थात घौ भूसंज्ञा के धातु परतः भवति नत्वम्। प्रकृतौ अर्थात भू प्रकृतौ मांग प्रकृतौ च परतः। भू प्रकृति ही वो धातु भोः भूसंज्ञायाः प्रकृति ही प्रकृति भूतो यो धातुः। यस्य धातोः एचः आत्वे कृते सति दारूपता जायते धारूपता जायते येन तस्य भूसंज्ञा भवति। तस्य प्रकृति भूतः धातुः कः? दा इति आत्वानन्तरं दा इति यद् रूपं तस्य प्रकृति भूतो धातुः देङ् रक्षणे इति। तस्य प्रकृति भूतो धातुः दो अवखण्डने इति। आत्वे कृते यत् धा इति रूपं यस्य भूसंज्ञा भवति तस्य प्रकृति भूतो धातुः धेट् पाने इति। एतेषां त्रयाणां ग्रहणं भवति भू प्रकृति शब्देन। यत्र आत्वं नास्ति तत्रापि भू प्रकृति शब्देन एतेषां त्रयाणां धातूनां ग्रहणं जायते। अतः प्रणिदयते इत्यत्र देङ् धातुः भू प्रकृतिः अस्ति। अतः तस्मिन् परतः निर्नकारस्य णत्वं भवति। प्रणिद्यति इत्यत्र दो अवखण्डने धातुः आत्वानन्तरं यद् रूपं दा इति तस्य प्रकृतिः अस्ति। अतः घु प्रकृतौ दो अवखण्डने इति धातौ परतः निर्नस्य णत्वं भवति। एवमेव धा इत्यस्य प्रकृतिः वर्तते धेट् पाने इति। अतः तस्मिन् परतः अपि निर्नस्य णत्वं भवति। अवगतः? घौ परेपि भवति यत्र घुसंज्ञा अस्ति तत्रापि भवति। आर्धातुकेषु लकारेषु देङ् रक्षणे दो अवखण्डने धेट् पाने इत्येषाम् आत्वानन्तरं घुसंज्ञा अस्ति। अतः तत्रापि भविष्यति घौ परतः। यत्र आत्वं नास्ति तत्र तु घुसंज्ञा नास्ति। तत्र कथं भविष्यति? तत्र घु प्रकृतौ परतः इत्यर्थे भविष्यति। यतोहि दारूपस्य प्रकृति भूतौ धातुस्तः देङ् रक्षणे दो अवखण्डने। धारूपस्य प्रकृति भूतो धातुः वर्तते धेट् पाने। अतः एतेषु अपि त्रिषु धातुषु परतः सार्वधातुकलकारेषु अपि भवति। किं भवति? निर्नस्य णत्वं भवति। अग्रे माङ् प्रकृतौ इत्यस्य व्याख्यानं तु मा शब्द व्याख्यान प्रसंगे सद्यः एव करिष्यति। करिष्यति अयं जनः करिष्यत्येव। एवं भू शब्दस्य व्याख्या मन्ये संजाता सम्यक् रूपेण भवद्भिः अवगतः अंगीकृतः अर्थः। घौ परतः अघु प्रकृतौ च परतः उपसर्गस्थात् निमित्तात् परस्य निर्नस्य णत्वं भवति। अतः षणानां धातूनाम् उदाहरणानि दत्तानि। अग्रे वर्तते मा। मा इत्यस्य स्थाने भाष्यकृता किं पठितं? माङ् इति। तेन किं भवति? तेन यः ङित् धातुः वर्तते माङ् तस्यैव ग्रहणं भवति। अङितः ग्रहणं न भवति। एकः धातुः वर्तते मा माने।
अयम निरनुबंधकः अस्ति, ङित् नास्ति। अदादिगणे मा माने इति धातुः अस्ति। माति मातः मान्ति इति रूपाणि भवन्ति। तस्य मा शब्दस्य अत्र ग्रहणं नास्ति। यतोहि भाषिकता मा इत्यस्य स्थाने मांग इति पाठः कृतः अस्ति। तेन ङित् यो मांग वर्तते तस्यैव ग्रहणं वर्तते। कः वर्तते ङित् मांग? मांग माने शब्दे च अयं धातुः जुहोत्यादौ वर्तते। तत्र रूपं भवति ङित्वात् आत्मनेपदी अस्ति, अतः रूपं जायते मिमीते, मिमीते, मिमाते, मिमते। लटि प्रथम पुरुषे रूपाणि सन्ति। कानि रूपाणि सन्ति? मिमीते, मिमाते, मिमते। अयं मांग धातुः अस्ति। किंच यथा पूर्वम् उक्तं प्रकृति शब्दस्य अन्वयः यथा घु शब्देन तथैव मांग शब्देन सह वर्तते। मांगी परतः अपि नेरनस्यणत्वं भवति, मांग प्रकृतौ परतः अपि नेरनस्यणत्वं भवति। मांगः प्रकृतिः कः अस्ति? मांगः प्रकृतिः अस्ति मेंग प्रणिदाने द्वादौ वर्तते। अयं धातुः द्वादौ अस्ति, ङित्वात् आत्मनेपदी अस्ति, मयते इति रूपं भवति। प्रणिदानं नाम विनिमयः, वस्तूनाम् आदान प्रदानं भवति, विनिमयः भवति। इदं वस्तु भवता गृहीतव्यम्, अस्य वस्तुनः स्थाने अन्यद् वस्तु मत्कृते दातव्यम्। गोधूमः गृह्यताम्, चणकः दीयताम् इति वस्तूनाम् आदान प्रदानं भवति विनिमयः। विनिमये अर्थे प्रणिदान शब्दः वर्तते, प्रत्यर्पणे अर्थे च। गृहीतस्य ऋणः यत् समर्पणं क्रियते, प्रत्यर्पणं क्रियते, तस्मिन् अर्थे अपि विनिमय प्रणिदान शब्दः वर्तते। मेंग अयं धातुः मांगः प्रकृतिः अस्ति। कुतः? आदि च उपदेशेषिति इति सूत्रेण अशिति विषये मेंगः एचः एकारस्य स्थाने आत्वे कृते मांग इति रूपं जायते। भवतां मनसि कश्चन अस्ति प्रश्नः, मेंग इत्यस्य आत्वे कृते मांग इति रूपं कथं जायते? अस्ति प्रश्नः। कः प्रश्नः अस्ति? मेंग इत्यत्र अन्त्यः कः अस्ति? नकारः। नकारः एच अस्ति? नहीं। तर्हि मेंग इति एजन्तम् अस्ति? नहीं। तदा तस्य आत्वं भवितुम् अर्हति? नहीं। तात्वाभावे मांग इति कथं भविष्यति? तर्हि मांग इत्यस्य प्रकृतिः मेंग इति कथं संजातः? मेंग इति धातुः मांग इत्यस्य प्रकृतिः कथं संजातः? आत्वं कदा भविष्यति? यदा नकारस्य संज्ञायां लोपो भविष्यति, तदा मे इति एजन्तो भविष्यति धातुः। तस्य आत्वे कृते मा इति रूपं भविष्यति, तदा तु स मांग नास्ति, म अस्ति। अत्र ग्रहणं कस्य वर्तते? मांगः। मांगी परतः, मांग प्रकृतौ च परतः। मांग प्रकृतिस्तु न संजातः मेंग इति। कस्य प्रकृतिः संजातः? मा इत्यस्य प्रकृतिः संजातः। तो कथम उच्यते मांग प्रकृतिः अस्ति मेंग, तस्मिन् परतः अपि प्रणिमयते इत्यत्र निर्णस्यणत्वं भवति इति। समाधानम् अस्ति बुद्धौ? किं समाधानम्? समाधानम् अस्ति किमपि प्रश्नस्य? नहीं। परिभाषा स्मरणीया। नानुबन्धकृतमनेजन्तत्वम्। मेंग इति धातुः नकारे अनुबन्धे विद्यमाने सत्यपि एजन्तः एव वर्तते। यतोहि नकारः यः अनुबन्धः तत्कृतम् अनेजन्तत्वम् एजन्त भिन्नत्वम् अस्य धातोः
नास्ति अपितु नकारे सत्यपि अयम एजंत एव। एजन्तत्वे बाधकः नास्ति नकारः, कुतः सः अनुबन्धः अस्ति। अनुबन्धनिमित्तकम् अनेजन्तत्वम् एजन्तभिन्नत्वं न भवति। तेन नकारे अनुबन्धे विद्यमाने एव एकारस्य आत्वे कृते मांग इति रूपं जायते। अतः मांग इत्यस्य प्रकृतिः संजातः कः मेंग इति। अतः तस्मिन् परतः अपि णत्वं भवति। मांग यः प्रतिपदोक्तः तस्मिन् परतः अपि। अतः प्रणिमीमीते प्रणिमयते इति रूपद्वयं जायते। मा इत्यनन्तरं वर्तते कः भूमा स्यति। स्यति शोभान्तकर्मणि दिवादौ वर्तते। तस्मिन् परतः अपि प्रणिष्यति। अत्र स्यति इत्यत्र यः धातोः अवयवः सकारः तस्य षत्वम् अपि भविष्यति। उपसर्गात् सुनोति सुवति स्तौति स्तोभति स्था सेनय सेधसि च संजस्वञ्जाम् इति सूत्रे स्यति इत्यस्य पाठः वर्तते। उपसर्गात् सुनोति सुवति स्यति इति। अतः उपसर्गः यः नि इति तत्स्थं यत् निमित्तम् इण् इकारः तस्मात् परः यः स्यति शो अंतकर्मणि इति धातुः तस्य यः आदेशरूपः सकारः। यतो हि उपदेशे शोपदेशः वर्तते। शो अंतकर्मणि धात्वादेशः सः इत्यनेन मूर्धन्य शकारस्य स्थाने दन्त्यः सकारः आदेशः अस्ति। तस्य सकारस्य मूर्धन्यादेशोऽपि भवति। निर्नकारस्य णत्वम् अपि भवति। अतः रूपं भवति प्रणिष्यति। स्यति इत्यग्रे किं भवति हन्ति। हन् धातोः रूपम् अनहिंसागत्योः अदादौ वर्तते। प्रणिहन्ति निर्नस्य णत्वे प्रणिहन्ति। तदनन्तरं किं वर्तते याति। या प्रापणे अदादौ वर्तते प्रणियाति नकारस्य णत्वे प्रणियाति। तदनन्तरं वाति। वा गतिगन्धनयोः अयमपि अदादिः प्रणिवाति। वातौ परतः निर्नकारस्य णत्वे प्रणिवाति। तदनन्तरं द्राति। द्रा कुत्सायां गतौ अयमपि अदादिः तस्मिन् परतः अपि निर्नस्य णत्वं प्रणिद्राति। तदनन्तरं सा सा भक्षणे वर्तते अयमपि अदादिः प्रणिप्साति। सातौ परतः निर्नकारस्य णत्वे प्रणिप्साति। तदनन्तरं वपति। डुवप बीज संताने क्षेत्रे बीज विकरणे विकीर्णे क्षेत्रे बीज विकीर्णे अर्थे क्षेत्रे बीजानि उप्यन्ते। तदनन्तरं प्ररोहाः अंकुराः आगच्छन्ति सस्यानि जायन्ते। कृषकः क्षेत्रे बीजानि वपति। वपतौ परतः निर्नकारस्य णत्वं भवति प्रणिवपति। तदनन्तरं वह वह प्रापणे वह वहति प्रणिवहति निर्नस्य णत्वे प्रणिवहति। तदनन्तरं शाम्यति। शमु उपशमे दिवादिः वर्तते। तस्मिन् परतः अपि निर्नस्य णत्वं भवति प्रणिशाम्यति। तदनन्तरं चिनोति। चयने अयं स्वादिः वर्तते। चिनोतौ परतः भवति निर्नस्य णत्वं प्रणिचिनोति। तदनन्तरं वेग्धि। दिह उपचये उपचयो वृद्धिः प्रणिवेग्धि। देह धातुः अदादौ वर्तते। एतानि उदाहरणानि संजातानि। अद्य अस्य सूत्रस्य सोदाहरणं व्याख्यानं संपूर्णतया संजातम्। अग्रे धात्वन्तरं वक्ष्यते। कः धातुः आयाति अग्रे रद विलेखने। रद विलेखने तस्य धातोः पाठः अग्रिमे पाठे भविष्यति। भवतु अत्रैव पाठ विरामो भवतु। ओम शान्ति
शांति शांति।